प्रियाः श्रोतृगणाः, आगतोऽस्मि पुनीत त्रिपाठी संस्कृत साप्ताहिकी कार्यक्रमम् अवलम्ब्य। कार्यक्रमेऽस्मिन् भवन्तः सर्वे शृण्वन्ति अनेकान् विषयान्। तावत् आगच्छन्तु कार्यक्रमस्यास्य शुभारम्भः मङ्गलाचरणेन सह क्रियते अस्माभिः। प्रथमं सुभाषितेन सह उपस्थितास्ति सहयोगिनी निधि तिवारी। शृण्मस्तावत्। क्षणशः कणशश्चैव वेद्यामर्थं च साधयेत्। क्षणत्यागे कुतो विद्या, कणत्यागे कुतो धनम्। भावार्थ: प्रत्येक क्षण विद्या का अभ्यास करना चाहिए और एक एक क्षण का व्यय न करते हुए धन का संग्रह करना चाहिए, क्योंकि क्षण के त्याग से विद्या प्राप्त नहीं हो सकती और कण के त्याग से धन का संग्रह नहीं हो सकता। भवन्तः यथा जानन्ति, संगीतं विना मनुष्यस्य सकारात्मक जीवनस्य सुखस्य च अनुभवो नैव भवति। तर्हि मधुरसङ्गीतैः सह प्रसङ्गानुभागं श्रावयति मम सहकक्षः नरेन्द्रदत्त सेमवालः। ध्येयं वदन्ति शिवमेव हि केचिदन्ये, शक्तिं गणेशमपरे तु दिवाकरं वै। रूपैस्तु तैरपि विभासि यतस्त्वमेव, तस्मात् त्वमेव शरणम् मम दीनबन्धो। नो सोदरो न जनको, जननी न जाया, नैवात्मजो न च कुलम् विपुलं बलं वा। सन्दृश्यते न किल कोऽपि सहायको मे, तस्मात् त्वमेव शरणम् मम दीनबन्धो। श्रोत्री समूहाः, साम्प्रतं कालः समागतः। साप्ताहिकी वार्तायाः सप्ताहपूर्वं घटितानां घटनानां वार्तां संकलय्य प्रस्तुतास्ति सहयोगिनी सुषमा कुमारी, या द्रुतगत्या वार्ताः प्रस्तौति। शृणोतु कृपया। प्रधानमन्त्रिणा नरेन्द्रमोदिना नवदिल्ल्यां नवमं रायसीना संवादं समुद्घाटितम्। प्रधानमन्त्रिणा यूनानदेशीय प्रधानमन्त्रिणा किरियाकोस मित्सोताकिस वर्येण समं द्विपक्षीय वार्ता विहिता। पंजाब हरियाणा उच्च न्यायालयेनोक्तं यत् यातायात वाहन अधिनियम प्रावधानान्तर्गतं ट्रैक्टर ट्रॉली एतादृशानि वाहनानि राजमार्गेषु प्रतिबन्धितानि। प्रशासनं प्रवर्तमान वर्षे जुलाई मासे आर्टिफिशियल इंटेलिजेंस इति विधेयकाय कृते नियामक प्रारूपस्य प्रस्तावम् अनुमोदनाय प्रस्तोष्यति। IPL इति इंडियन प्रीमियर लीग क्रिकेट स्पर्धायाः 17तमीय संस्करणं मार्च मासे 22 तारिकातः प्रारप्स्यति। आयुष मंत्री सर्बानंद सोनोवालः आयुर्वेद माध्यमेन स्वास्थ्य अन्वीक्षण प्रबन्धनस्य च राष्ट्रिय परियोजना शुभारम्भितवान्। पोत परिवहन जलमार्ग मन्त्रालयेन पोत निर्माण अनुरक्षणं च इति विषयमाधृत्य नवदिल्ल्यां कार्यशाला एका समायोजिता।
प्रियाः श्रोतारः, भवतां समेषां जिज्ञासानां समाधानाय ज्ञानाभिवर्धनाय च ज्ञानविज्ञानक्रमस्य प्रभागे सुरेशचन्द्र शर्मणा सह उपस्थिताः वर्तन्ते राजस्थानस्य संस्कृत शिक्षा विभागस्य पूर्व सहायक निदेशकाः श्री बहादुर सिंह गुर्जर महाभागाः। ज्ञानसंवलितम् एनं प्रभागम् आगच्छन्तु, मिलित्वा शृण्मः। यया सर्वमिदं व्याप्तं जगत्स्थावरजङ्गमं तां धेनुं शिरसा वन्दे भूतभव्यस्य मातरम्। प्रियाः सुरभारती समुपासकाः श्रोतृवर्याः, पुनरेकवारं स्वागतं समेषां भवताम् अत्र आकाशवाण्याम् एतस्मिन् प्रभागे संवादाय अद्य अस्माभिः सह समुपस्थिताः सन्ति राजस्थान प्रदेशे संस्कृत शिक्षा विभागे पूर्व सहायक निदेशक पदासीनाः श्री बहादुर सिंह गुर्जर वर्याः। गुर्जर महोदयानां हर्षातिरेकाभिनन्दन वचोभिः आकाशवाणी पक्षतः अहं सुरेश चन्द्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च व्याहरामि। सर्वेभ्यः विद्वज्जनेभ्यः सुधी श्रोतृभ्यश्च नमो नमः। वन्दे भारत मातरम्, वन्दे गोमातरम्। महोदयाः, गावः हि कृष्णप्रियाः। सर्वप्रथमः प्रश्नः यत् प्राचीन भारतीय इतिहासे गवां स्थितिः कीदृशी आसीत्, केन प्रकारेण च गावः पूज्यन्ते स्म इति विषये अस्माकं श्रोतारः ज्ञातुमिच्छामः। यया सर्वमिदं व्याप्तं जगत स्थावर जंगमं तां धेनुं शिरसा वन्दे भूतभव्यस्य मातरम्, गो मातरं सादरं नमामि। भारत देशे प्राचीन काले गवां स्थितिः बहु श्लाघ्यः आसीत्। श्रूयते यत् नन्दगृहे 9 लक्ष परिमिताः धेनवः आसन्। वस्तुतः साम्प्रतं प्रयुज्यमानः शब्दः धनवान् इति प्राचीन काले धेनुवान् इत्यस्य एव विकृत रूपे प्रस्तूयते। धेनूनां संख्या आधारेण एव परिवारस्य प्रतिष्ठा निश्चिता भवति स्म। गवां दुग्धं तु मेध्यं पुष्टिकरं रोगनाशकं बुद्धिवर्धकं च भवति। यतो हि तस्मिन् अर्थात् दुग्ध मध्ये कैरोटीन इति लाभकारी पदार्थ मिलति एव। जनः यदि गोदुग्धं सेवते तर्हि कदापि जीवने रुग्णः न भवति। हृदयरोगिणां कृतेऽपि गोदुग्धं पथ्यं भवति। यद्यपि चिकित्सकः कथयति यत् हृदयरोगिभ्यः दुग्धं न दातव्यम्। एकदा अकबरेण वीरवरं प्रति प्रश्नः कृतः यत् भो वीरवर कस्य दुग्धं श्रेष्ठं भवति? तदा तेन उक्तं यत् राजन् दुग्धं तु महिष्या एव बलीयं भवति, श्रेष्ठं भवति। तदा अकबरः अब्रवीत् यत् अरे वीरवर भवतां संस्कृतौ तु श्रूयते यत् गोदुग्धं श्रेष्ठम् इति श्रुत्वा वीरवरः सगर्वम् अवोचत् यत् मान्यवर दुग्धं तु महिष्या एव सम्यक् भवति, धेनोस्तु अमृतं भवति न तु दुग्धम्। श्रूयते इतिहासे अपि राजा दिलीपः स्वभार्यया सुदक्षिणया सह कामधेनु सुतां नन्दिनीं सेवितुं वनं प्रत्यागच्छत्। तदीय कृपा एव तेन रघु सदृशः पुत्रः प्राप्तः। भगवान् कृष्णोऽपि द्वापर युगे गाः ऐचार्यत्। गावो अपि कृष्णस्य अग्रे पृष्ठे च निवसन्ति स्म। उक्तम् अपि च गावो मे अग्रतः सन्तु, गावो मे सन्तु पृष्ठतः, गावो मे परितः सन्तु, गवां मध्ये वसाम्यहम्। बहु समीचीनं प्रतिपादितं भवता। मान्यवर्याः, गोमातॄणां दुग्धाद्युत्पादाः स्वस्थ जीवनाय अमृततुल्याः कथ्यन्ते। सम्प्रति प्रश्नः यत् चिकित्सात्मकरूपेण स्वस्थतारूपेण च गोमातॄणां दुग्धाद्युत्पादाः कथम् उपयोगिनः? गवां लघुआन्त्रम् इत्युक्ते छोटी आंत 80-100 परिमितं भवति। विस्मयम् अपि भोजनं रसं दुग्धे गोमूत्रे च प्रविष्टं न भवति। गोसु सूर्यकेतु इति नाम्ना नाडी भवति। सा सूर्यस्य प्रकाशं प्राप्य कैरोटीन इति पदार्थस्य
श्रवणं करोति। तेन रसायनं निर्मितं भवति। अनेन रोगाणाम् उपचाराय गोदुग्धेन महान् लाभः प्राप्यते। आयुर्वेदे गोमूत्रं विषनाशकं रसायनं त्रिदोषनाशकं च भवति। एतस्य विश्लेषणेन वैज्ञानिकानुसारः 24 तत्त्वानि भवन्ति। यैः शरीरस्य सौष्ठवं प्राप्यते। गोमयम् अपि विषनाशकं भवति। केनचित् सर्पादिना दृष्टोऽपि जनः गोमयस्य विलेपनेन पानेन च स्वस्थं भवति चेत् तस्य विषशमनं भवति। प्रसवं शल्यचिकित्सा विना एव सुखेन कारयितुं गोमयस्य रसपानेन भवति। जूनागढ़ कृषि विश्वविद्यालयस्य वैज्ञानिकाः 4 वर्षाणि यावत् गोषु अन्वेषणं कृत्वा ज्ञातवन्तः यत् 1 लीटर परिमिते गोमूत्रे 3 मिलीग्रामतः 10 मिलीग्राम यावत् सुवर्णम् इत्युक्ते आयनिक सुवर्णं प्राप्यते। गोमूत्र मध्ये 388 इति तत्त्वानि भवन्ति। तेषु औषधीय गुणः। गुरुवर्याः संवाद प्रभागस्य एतस्य अन्तिमे अंशे ज्ञातुमिच्छामः यत् साम्प्रतिके वर्तमाने समये कथं गोमातॄणां स्थितिः दरीदृश्यते। सामान्यजनेभ्यः एतद् विषये भवतां सन्देशः कः? गावः मानवमात्रस्य कृते प्राचीनकाले अपि वर्तमाने अपि उपयोगिताम् अर्हन्ति। यतोहि गौ चलौषधालयरूपेण वर्तते। कस्यापि गृहे धेनुरस्ति चेत् सपरिवारे पञ्चगव्यस्य यथावसरं मात्रानुगुणं सेवते तर्हि कदापि कोऽपि जनः रुग्णतां न प्राप्नोति। यथोक्तं वसिष्ठेन घृत क्षीर प्रदा गावो घृतयोन्यो घृतोद्भवः घृतनद्यो घृतावर्ता ता मे सन्तु सदा गृहे। घृतं मे हृदये नित्यं घृतं नाभ्यां प्रतिष्ठितं घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितम्। अर्थात आयुर्घृतम् इत्थं राष्ट्रोस्य उन्नतये कृषि क्षेत्र विकासाय भूमिम् उर्वरां कर्तुं स्वास्थ्यलाभाय च गवां महन् महत्त्वमस्ति। अवसरेऽस्मिन् अहं वक्तुमिच्छामि यत् गावोः न केवलं भारते अपितु समग्र विश्वे मानवकल्याणाय वर्तन्ते। अन्ते च अहं श्लोकमाध्यमेन वक्तुमिच्छामि। धेनुर्मदीया सबला सुपुष्टा तृणं बुचं खादति नात्र चित्रम् पीत्वा जलं यच्छति शुद्धदुग्धम् दुग्धेन सर्वे सबला भवन्ति दुग्धेन सर्वे सबला भवन्ति। गोभिः विप्रैश्च वेदैश्च सतीभिः सत्यवादिभिः अलुब्धैः दानशूरैश्च सप्तभिर्धार्यते मही। अत एव उच्यते यत् गावोः विश्वस्य मातरः इति साधु। मान्य महोदयाः, गोमातॄणां विषये भवद्भिः प्रतिपादितैः आशीर्वचनैः वयं धन्याः। आकाशवाणी पक्षतः पौनः पुन्येन हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। मम कृते गावो विश्वस्य मातरः इति महनीय विषये विचारान् प्रकटयितुम् अवसरः दत्तः। एतदर्थम् अहम् आकाशवाण्याः कार्यकर्तॄणाम् अधिकारिणां सुधीश्रोतॄणां च कृते हार्दम् आभारं प्रकटयामि। संस्कृत समुपासकाः अयि श्रोतारः, संस्कृत संसारे उत्पद्यमानानां संगोष्ठीनां कार्यशालानां च विषयान् आधृत्य उपस्थितो विद्यते अस्माकं सहयोगी पुरुषोत्तम शर्मा। सविस्तारं प्रतिपादयति अमुम् अनुभागम्। केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथमो दीक्षान्त महोत्सवः मार्च मासस्य 7 दिने आयोजयिष्यते। अस्मिन् महोत्सवे राष्ट्रपतिः द्रौपदी मुर्मुः, शिक्षामन्त्री धर्मेन्द्र प्रधानः च उपस्थितौ भविष्यतः। श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालये शुक्रवासरे विशिष्टं व्याख्यानम् आयोजितम्। अत्र विशिष्ट व्याख्याने पुष्पेन्द्र कुलश्रेष्ठः मुख्यवक्तृत्वेन राष्ट्रनिर्माणे यूनां भूमिकां प्रतिपादितवान्। केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य शोधविभागेन सोममंगलवासरयोः 2 दिवसीया राष्ट्रिया संगोष्ठी समायोजिता।
यत्र राष्ट्रिय शिक्षा नीतौ शोध संभावनेति विषये विद्वद्भिः परिचर्चा कृता। महर्षि सान्दीपनि राष्ट्रिय वेद विद्या प्रतिष्ठानस्य वेद शोध केन्द्रेण राष्ट्रिया संगोष्ठी बुधवासरे आयोजिता। अस्यां संगोष्ठ्यां वेदेषु गणितमिति विषये आयुष शुक्लः विशेष वक्तव्यम् उपस्थापयत्। श्रोतारः, एतस्मिन् कार्यक्रमे बालेभ्यः अपि अनुभागः समाहितो वर्तते। बालानां सुखबोधाय ज्ञानानुरञ्जनाय च बालवल्लरी प्रभागः कथ्यते सहयोगिनया अस्माकं साधनाशर्मणा। बालाः, अद्य अहं कथां श्रावयामि। कथायाः शीर्षकः अस्ति धन्या मातुः महिमा। एकः बालकः आसीत्। तस्य नाम आलः आसीत्। एकदा सः मातरम् अपृच्छत्, मातः, मूर्खः कः भवति? माता अवदत्, यः बुद्धिहीनः भवति स मूर्खः। सः बालकः दुःखी अभवत्। पुनः अकथयत्, तदा अहं बुद्धिहीनः अस्मि। विद्यालये सर्वे मां मूर्खः इति कथयन्ति। अधुना अहं विद्यालयं न गमिष्यामि। माता अवदत्, पुत्र, निराशः मा भव। अहं त्वां पाठयिष्यामि, त्वं मूर्खः न असि। माता बालकं प्रतिदिनम् अपाठयत्। सः बालकः अपि परिश्रमेण अपठत्, मातुः सेवां च अकरोत्। एकस्मिन् दिवसे सः महान् वैज्ञानिकः अभवत्। तस्य नाम थॉमस् अल्वा एडिसन इति आसीत्। विद्युद्दीपकः, ग्रामोफोन् यन्त्रं, चलच्चित्रयन्त्रम् इत्यादीनि वस्तूनि अस्यैव महावैज्ञानिकस्य आविष्काराः सन्ति। अत एव बालाः उच्यते माता एव मार्गदर्शिका अस्ति। मे प्रियाः बान्धवाः, सकलकार्यक्रमस्यास्य अवसानम् एतेन प्रसङ्गेन एक भारत श्रेष्ठ भारत इत्यनेन सह भूयते। प्रभागोऽयं प्रस्तूयते मम सहयोगिनया मुदिता वेतालेन। प्रथमं वाक्यमस्ति भारतस्य दक्षिणभागे केरलमस्ति। पहला वाक्य है भारत के दक्षिण भाग में केरल राज्य है। सिंधी में भारत के दक्षिण भाग में केरल राज्य आहे। द्वितीयं वाक्यमस्ति अस्य राजधानी तिरुवनंतपुरम अस्ति। दूसरा वाक्य है इसकी राजधानी तिरुवनंतपुरम है। सिंधी में हिणजी राजधानी तिरुवनंतपुरम आहे। तृतीयं वाक्यमस्ति अस्य पश्चिम भागे अरब सागरः अस्ति। तीसरा वाक्य है इसके पश्चिम भाग में अरब सागर स्थित है। सिंधी में हिणजी पश्चिम भाग में अरब सागर आहे। चतुर्थं वाक्यमस्ति पूर्व भागे वन संपदा पूर्णाः पर्वताः सन्ति। चौथा वाक्य है पूर्व भाग में वन संपदा से परिपूर्ण पर्वत स्थित है। सिंधी में पूर्व भाग में वन संपदाओं में पूरो पर्वत आहे। पंचमं वाक्यमस्ति केरल इति ईश्वरस्य स्वभूमिः अपि कथ्यते। पांचवा वाक्य है केरल को ईश्वर की अपनी भूमि भी कहा जाता है। सिंधी में केरल खे ईश्वर जी पेंजी भूमि चयो वेंदुआ। धन्यवादाः। श्रोतारः, कार्यक्रमः अयं सम्प्रति समापन्नो भवति। आशास्ति यत् भवन्तः सर्वे सुखानुभवं कुर्वन्ति। अधुना कार्यक्रमस्य पुष्टिकरणं भवतां समेषां प्रतिपुष्टिप्रक्रियया भवति। तावत् भवतां प्रतिपुष्टिः जिज्ञासा मार्गदर्शनम् अस्मान् सर्वदैव प्रेरयति। स्वीय प्रतिक्रियां nsdsanskrit@gmail.com इत्यत्र सम्प्रेष्य अस्मान् अनुगृहीताः कुर्वन्तु। तावत्पर्यन्तं कार्यक्रमस्य उद्घोषकस्य प्रणमाञ्जलिं स्वीकुर्वन्तु भवन्तः। नमो नमः। शुभं मङ्गलं च।